गावो मे व्यग्रतः सन्तु, गावो मे सन्तु पृष्ठतः, गावो मे हृदये सन्तु, गवां मध्ये वसाम्यगम्। सुरभिरु वैष्णवी माता नित्यं विष्णुपदे स्थिता, गोग्रासस्तु मया दत्तः सुरभे प्रतिगृह्यता। गावो मे मातरः सर्वाः, सर्वे मे पितरो वृषाः, ग्रासमुष्टिं मया दत्तम् सुरभि प्रतिगृह्यताम्। फलानां गोसहस्रस्य प्रदानात् ब्राह्मणोत्तमे, सर्वतीर्थाधिकं पुण्यम् इत्युक्तं ब्रह्मणा पुरा। इति श्रीमन्महाभारते भीष्मयुधिष्ठिरसंवादे गोसावित्रीस्तोत्रम्।